Namaskarbhyah, Sarvesham Hardam Swagatam. Welcome you all to this Learn to Chant Srimanarayaniam class. Start with the Prarthana Slokas. Shuklam Bharatharau Vishnum Shashivarnam Chaturbhujam Prasannavatanan Thyayet Sarva Vikhnopashantaye Gurur Brahma Gurur Vishnuhu Gurur Devo Maheshwaraha Guru Sakshat Parabrahma Tasmai Shri Gurave Namaha Saraswati Namastubhyam Varade Kamarupini Vidyarambham Karishyami Siddhar Bhavatu Me Sada पीताम्बरङ्करविराजित शङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं कृति भावयामि सूर्यस्पर्धिकिरीटमूर्ध्वतिलकप्रोद्भासि फालान्तरं कारुण्याकुलनेत्रमार्द्रकसितोल्लासं सुनासापुटं गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभं त्वद्रूपौवनमाल्यकारपटलश्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्कसङ्कतगदा शङ्खारि पङ्केरुहाम् काञ्चित् काञ्चन काञ्चिलाञ्चितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदाम् मूर्तिं तवार्तिच्छिदम् सर्वेभ्यः पुनः स्वागतम्। अथ सप्ताशीतितमं दशकं कुचेलोपाख्यानम् अथ पंचमः श्लोकः। प्रपूजितं प्रियया च वीजितं करे गृहीत्वा कथयः पुरा कृतं यदिन्धनार्थं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने प्रपूजितं प्रियया च वीजितं करे गृहीत्वा कथयः पुरा कृतं यदिन्धनार्थं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने. So yeah, the Kuchala is now in Dwarka with in the house in the one of the houses of Vishnu with his consort, and he was well received by the Lord himself, well received. Then Prapujidam was well honored by the his old friend, his old classmate. Then tam Prapujidam tam Priyacha Vijidam, and fanned by thy consort herself, the Lord's consort Rukmini herself fanned Kuchala. So, Kare Grihitva, taking by the hand, Kare Grihitva, Gurudara Chodidaihi, Gurudara Chodidaihi. That is, at the request of the teacher's wife. So, the Lord was now remembering those days, those asrama days. So, at that time, one day, Gurudara Chodidaihi, that is, at the request of the teacher's wife, Indhanartham, that is, for collecting fuel. This wood, for burning the fire, wood. That is, Kanane in the forest. Kanane in the forest. Apartu Varsham. At that time, there was unseasonal rain. There was rain on that day. When both of them went to the forest to collect firewood, then there was a unseasonal rain. And then Amarshi was born. Amarshi. Tadamarshi. So they were born. Then Yat Tat Purakritam. Yat Tat Purakritam. Yat Tat Purakritam. That is, that old incident. Purakritam. Yat Tat Purakritam. Akathayaha.
That is, thou did narrate that old what happened during that time. The Lord talked about that, yeah, to Kujala. He was well honored by thee and fanned by thy consort herself. Taking his hands in thine, thou did then narrate how once you both went to the forest to gather fuel at the request of your teacher's wife and got caught in an unseasonal rain. प्रपूजितं प्रियया च बीजितं करे गृहीत्वा कथयः पुरा कृतं यदिन्धनार्थं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने कामाक्षी के भगिनी प्रपूजितं कामाक्षी के भगिनी Yes, Bhagini. प्रपूजिदन्तं प्रपूजितन्तं प्रियया च बीजितं प्रियया च बीजितं प्रियया च बीजितं करे गृहीत्वा करे गृहीत्वा करे गृहीत्वा akathayah akathayah when you split it you tell that akathayah akathayah अकथयः अकथयः पुराकृतं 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 यदिन्धनार्थं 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 गुरुदार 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 चोदितैः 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 अपर्तुवर्षम् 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 तदमर्षि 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 आनने कानने कानने प्रपूजितन्तम् प्रपूजिदन्तं प्रपूजिदन्तं प्रियया च बीजितम् प्रियया च बीजितं प्रियया च बीजितं करे गृहीत्वा करे गृहीत्वा करे गृहीत्वा अकथयः पुराकृतम् अकथयः पुरा कृतम् अकथयः पुरा कृतम् यदिन्धनार्थम् यदिन्धनार्थं यदिन्धनार्थं गुरुदारचो यदिन्धनार्थं गुरुदारचोदितैः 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 अपर्तुवर्षम् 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 तदमर्षिकानने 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 प्रपूजितन्तं प्रियया च बीजितम् प्रपूजिदन्तं प्रियया च बीजितं प्रपूजिदन्तं प्रियया च बीजितं करे गृहीत्वा कथयः पुराकृतम् करे गृहीत्वा कथयः पुरा कृतम् करे गृहीत्वा कथयः पुरा कृतम् यदिन्धनार्थं गुरुदारचोदितैः यदिन्धनार्थं गुरुदारचोदितैः यदिन्धनार्थं गुरुदारचोदितैः अपर्तुवर्षन् तदमर्षिकानने अपर्तुवर्षं तदमर्षिकानने अपर्तुवर्षं तदमर्षिकानने प्रपूजितन्तं प्रियया च बीजितं करे गृहीत्वा कथयः पुराकृतम् प्रपूजिदन्तं प्रियया च बीजितं करे गृहीत्वा कथयः पुरा कृतम्
प्रपूजिदन्तं प्रियया च बीजितं करे गृहीत्वा कथयः पुरा कृतम् यदिन्धनार्थं उदारचोदितैः अपर्तुवर्षन् तदमर्षिकानने यदिन्धनार्थं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने यदिन्धनार्थं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने प्रपूजितं प्रियया च बीजितं करे गृहीत्वा कथयः पुरा कृतम् यदिन्धनार्थं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने प्रपूजितं प्रियया च बीजितं करे गृहीत्वा कथयः पुरा कृतम् यदिन्धनार्थं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने उत्तम शारदा शिवरामन् भगिनी प्रपूजितं प्रियया च बीजितं करे गृहीत्वा कथयः पुरा कृतम् यदिन्धनार्थं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने प्रपूजितं प्रियया च बीजितं करे गृहीत्वा कथयः पुरा कृतम् यदिन्धनार्थं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने उत्तम गच्छतु सुषमा महेश भगिनी सुषमा महेश भगिनी प्रपूजितं तं प्रियया च वीजितं करे गृहीत्वा कथयः पुरा कृतं यदिन्धनार्थं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने प्रपूजितं तं प्रियया च वीजितं करे गृहीत्वा कथयः पुरा कृतम् यदिन्धनार्थं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने उत्तम गीता आर्के भगिनी प्रपूजितं प्रियया च बीजितं करे गृहीत्वा कथयः पुरा कृतम् यदिन्धनार्थं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने प्रपूजितं प्रियया च बीजितं करे गृहीत्वा कथयः पुरा कृतम् यदिन्धनार्थं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने उत्तम गच्छतु राजेश्वरी शिवशंकर भगिनी प्रभूजितं प्रियया च वीजितं करे गृहीत्वा कथयः पुरा कृतं यदीन्धनार्थं गुरुतारचोदितैः अपर्तुवर्षं ददमर्षिकानने प्रभूजितं प्रियया च वीजितं करे गृहीत्वा कथयः पुरा कृतं यदीन्दनाथं गुरुदारचोदितैः अपर्तुव मीनाक्षी नारायणन भगिनी प्रपूजितं प्रियया च बीजितं करे गृहीत्वा कथयः पुरा कृतं यदिन्धनार्थं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने
प्रपूजितं तं प्रियया च विजितं करे गृहीत्वा कथयः पुरा कृतं यदिन्धनार्तं गुरुदारचोदितैः अपर्तुवर्षन् तदमर्षिकानने उत्तम वचन त्रपाद्युषोऽस्मात् पृथुकं बलादथ प्रगृह्य मुष्टौ सकृताशिते त्वया कृतं कृतन्नन्वियतेति सम्भ्रमात् रमा किलोपेत्य करं रुरोधते त्रपाद्युषोऽस्मात् पृथुकं बलादथ प्रगृह्य मुष्टौ सकृताशिते त्वया कृतं कृतन्नन्वियतेति सम्भ्रमात् रमा किलोपेत्य करन् रुरोधते. So atha, then atha is here, atha, then trapajushaha, that is who was feeling very shy. Kuchala was feeling very shy. No, he had brought that flattened rice. So to take it out and give it to the Lord, he was feeling very shy. Asmat, from him, from the Kuchala, Twaya, by thee, Balat, forcibly, Balat is here. Balat, forcibly, Prithukam pragrihya. That is snatching that flattened rice from Kuchela. Mushtau sakrit ashite. Mushtau sakrit ashite. When a handful was eaten just once, forcibly the Lord took from him, and in his handful was eaten just once. Then kritam, Rama came down running. Sambhramat upetya, that is upetya is here. Approaching in consternation. She was very much in consternation. So, Yata nanu kritam. Yata nanu kritam. This much is enough. She came running to the Lord and told, no, this is enough. Like that. Iti saying thus, te karam, thy hand, rurotha kila, did hold back. She did hold back the Lord's hand before he took another handful to eat. She, I don't know why she stopped you. Okay. On thy taking the flattened rice by force from the shy Kuchala and eating just one handful, Rukmini rushed to thee in consternation and held back thy hand, saying, this much is enough. Rukmini came down and stopped Lord from taking further. त्रपात्युषोऽस्मात् पृथुकं बलादथां प्रगृह्य मुष्टौ सकृताशिते त्वया कृतं कृतन्नन्वियतेति सम्भ्रमात् रमा किलोपेत्य करं रुरोधते. ರಾಧಾರಾಣಿ ಬಸಪತ್ತಿನಿ ಭಗಿನಿ. त्रपाजुषः अस्मात् पृथुकं बलात् अथ प्रगृह्य मुष्टौ सकृदाशिते त्वया कृतं ननु ईयता इति सम्भ्रमात् रमा किल
रमा किल उपेत्य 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 करं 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 रुरोधते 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 त्रपाजुषोऽस्मात् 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 पृथुकं बलादथ पृथुकं बलादथ पृथुकं बलादथ प्रगृह्य मुष्टौ प्रगृह्य मुष्टौ प्रगृह्य मुष्टौ सकृदाशिते त्वया सकृदाशिते त्वया सकृदाशिते त्वया कृतं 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 नन्वियतेति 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 सम्भ्रमात् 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 रमाकिलोपेत्य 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 करं रुरोधते करं रुरोधते करं रुरोधते त्रपाजुषोऽस्मात् पृथुकं बलादथ त्रपाजुषोऽस्मात् पृथुकं बलादथ त्रपाजुषोऽस्मात् पृथुकं बलादथ प्रगृह्य मुष्टौ सकृदाशिते त्वया प्रगृह्य मुष्टौ सकृदाशिते त्वया प्रगृह्य मुष्टौ सकृदाशिते त्वया कृतं कृतन्नन्वियतेति सम्भ्रमात् कृतं कृतन्नन्वियतेति सम्भ्रमात् कृतं कृतन्नन्वियतेति सम्भ्रमात् रमाकिलोपेत्यकरं रुरोधते रमाकिलोपेत्य करं रुरोधते रमाकिलोपेत्य करं रुरोधते त्रपाजुषोऽस्मात् पृथुकं बलादथ प्रगृह्य मुष्टौ सकृदाशिते त्वया त्रपाजुषोऽस्मात् पृथुकं बलादथ प्रगृह्य मुष्टौ सकृदाशिते त्वया त्रपाजुषोऽस्मात् पृथुकं बलादथ प्रगृह्य मुष्टौ सकृदाशिते त्वया कृतं कृतन्नन्वियतेति सम्भ्रमात् रमाकिलोपेत्यकरं रुरोधते कृतं कृतन्नन्वियतेति सम्भ्रमात् रमाकिलोपेत्यकरं रुरोधते कृतं कृतन्नन्वियतेति सम्भ्रमात् रमाकिलोपेत्यकरं रुरोधते त्रपाजुषोऽस्मात् पृथुकं बलादथ प्रगृह्य मुष्टौ सकृदाशिते त्वया कृतं कृतन्नन्वियतेति सम्भ्रमात् रमाकिलोपेत्यकरं रुरोधते त्रपाजुषोऽस्मात् पृथुकं बलादथ प्रगृह्य मुष्टौ सकृदाशिते त्वया कृतं कृतन्नन्वियतेति सम्भ्रमात् रमाकिलोपेत्यकरं रुरोधते उत्तम गच्छ मालती बालाजी भगिनी त्रपाजुषोऽस्मात् पृथुकं बलादथ प्रगृह्य मुष्टौ सकृदाशिते त्वया कृतं कृतन्नन्वियतेति सम्भ्रमात् रमाकिलोपेत्यकरं रुरोधते त्रपाजुषोऽस्मात् पृथुकं बलादथ प्रगृह्य मुष्टौ सकृदाशिते त्वया
कृतं कृतन्नन्वियतेति सम्भ्रमात् रमाकिलोपेत्य करं रुरोधते। उत्तम, वचन। रामलक्ष्मी भगिनी। प्रपाचुषोऽस्मात् पृथुकं बलादतः प्रगृह्य मुष्टौ सकृताशिते त्वया कृतं कृतन्नन्वियतेति सम्भ्रमात् रमाकिलोपेत्य करं रुरोधते त्रपाशुजोऽस्मात् पृथुकं बलादथ प्रहृह्य मुष्टौ सकृताशिते त्वया कृतं कृतन्नन्वियतेति सम्भ्रमात् रमाकिलोपेत्य करं रुरोधते। उत्तम, वचन। आर हेमलता भगिनी। त्रपाजुषोऽस्मात् पृथुकं बलादथ प्रहृह्य मुष्टौ सकृदाशिदे त्वया कृतं कृतन्नन्वियतेति सम्भ्रमात् रमाकिलोपेत्यकरं रुधोदते त्रपाजुषोऽस्मात् पृथुकं बलादथ प्रहृह्य मुष्टौ सकृदाशिषे त्वया सकृताशिदे त्वया कृतं कृतन्नन्वियतेति सम्भ्रमात् रमाकिलोपेत्यकरं रुदोधते। उत्तम। ललिता गणेश भगिनी। त्रपाजुषोऽस्मात् पृथुकं बलादथ प्रगृह्य मुष्टौ सकृदाशिते त्वया कृतं कृतन्नन्वियतेति सम्भ्रमात् रमाकिलोपेत्य करं रुरोधते त्रपाजुषोऽस्मात् पृथुकं बलादथ प्रगृह्य मुष्टौ सकृदाशिते त्वया कृतं कृतन्नन्वियतेति सम्भ्रमात् रमाकिलोपेत्य करं रुरोधते। उत्तम। भक्तेषु भक्तेन समानितस्त्वया पुरीं वसन्नेकनिशां महासुखं बता परेद्युर्द्रविणं विनाययौ विचित्ररूपस्तव खल्वनुग्रहः भक्तेषु भक्तेन समानितस्त्वया पुरीवसन्नेकनिशां महासुखं बता परेद्युर्द्रविणौ विनाययौ विचित्ररूपस्तव खल्वनुग्रहः भक्तेषु भक्तेन त्वया, that is by thee who are devoted to thy devotees. The Lord is devoted to his devotees. Bhaktishu bhaktena tvaya manitaha, being honored, saha, he mahasukham, very happily, eka nisham purim vasan, residing in thy city for one night. Kuchela stayed in the Lord's city for one night. Aparetyuhu, bata aparetyuhu, the next day, dravinam bina, empty-handed, without any money. He was not given anything. Just dravinam bina, without any money. Yayaupata, went back, alas, because his wife expected the Lord would help, but without giving any money, nothing, he went back, alas. Vijitra Rupaha Kalu, that is, takes various forms indeed. Anugrahaha, Tava Anugrahaha, that is, the Lord's blessing takes various forms. So that's what he feels, that he didn't go, he went without anything. Just next day he said bye-bye and then left. Being honored by thee, the devotee of thy devotees, he resided in thy city very happily for one night and went back the next day without any money.
Thy blessing takes various forms indeed. Bhakteshu bhakteena samanitasttvaya puri vasanne kanisham mahasukham bata paretyur dravinau vinayayau vichitra rupastava khalvanugraha. Continue. Selvi Subramanian Bhagini. Bhakteshu भक्तेषु भक्तेषु bhaktena भक्तेन भक्तेन samanitasttvaya समानितस्त्वया समानितस्त्वया puri vasan पुरी वसन् ekanisham एकनिशां महासुखं bata भत aparedyuhu अपरेद्युः dravinau vina ययौ विचित्ररूपः तव खलु अनुग्रहः Bhakteshu भक्तेन समानितस्त्वया puri vasannekanisham वसन्नेकनिशां महासुखं bata paredyuhu बतापरेत्युः dravinau विनाययौ विचित्ररूपस्तव खल्वनुग्रहः Bhakteshu bhaktena samanitasttvaya puri vasannekanisham mahasukham bata paredyur dravinau vinayayau भतापरेत्युर्द्रविणौ विनाययौ vichitrarupastava खल्वनुग्रहः Bhakteshu bhaktena samanitasttvaya puri vasannekanisham mahasukham भक्तेन समानितस्त्वया पुरीं वसन्नेकनिशां महासुखम् भक्तेन समानितस्त्वया पुरीं वसन्नेकनिशां महासुखम् bata paredyur dravinau vinayayau vichitrarupastava kalvanugraha बतापरेत्युर्द्रविणौ विनाययौ विचित्ररूपस्तव खल्वनुग्रहः
बता परेत्योर्द्रविणौ विनाययौ विचित्ररूपस्तव खल्वनुग्रहः भक्तेषु भक्तेन समानितस्त्वया पुरीं वसन्नेकनिशां महासुखम् बतात्परेद्योर्द्रविणौ विनाययौ विचित्ररूपस्तव खल्वनुग्रहः भक्तेषु भक्तेन समानितस्त्वया पुरीं वसन्नेकनिशां महासुखम् बता परेत्योर्द्रविणौ विनाययौ विचित्ररूपस्तव खल्वनुग्रहः। लक्ष्मी एच.एस. भगिनी। भक्तेषु भक्तेन समानितस्त्वया पुरे वसन्नेकनिशां महासुखम् बता परेद्योर्द्रविणौ विनाययौ विचित्ररूपस्तव खल्वनुग्रहः भक्तेषु भक्तेन समानितस्त्वया पुरे वसन्नेकनिशां महासुखम् बता परेद्योर्द्रविणौ विनाययौ विचित्ररूपस्तव खल्वनुग्रहः। मैत्रेयी गणेश भगिनी। भक्तेषु भक्तेन समानितस्त्वया पुरि वसन्नेकनिशां महासुखम् बदा परेद्युद्रविणौ विनाययौ विचित्ररूपस्तव खल्वनुग्रहः भक्तेषु भक्तेन समानितस्त्वया पुरी वसन्नेकनिशां महासुखम् बदा भरेद्युद्रविणौ विनाययौ विचित्ररूपस्तव खल्वनुग्रहः। मातांगी भगिनी। भक्तेषु भक्तेन समानितस्त्वया पुरीवसन्नेकनिशां महासुखम् बता परेद्युद्रविणं विनाययौ विचित्ररूपस्तव खल्वनुग्रहः भक्तेषु भक्तेन समानितस्त्वया पुरीवसन्नेकनिशां महासुखम् बता पुरेद्युर्द्रविणं विनाययौ विचित्ररूपस्तव खल्वनुग्रहः बता परेद्युः बता परेद्युः अपरेद्युः नेक्स्ट डे मॉर्निंग द्रविणं विनाययौ अपरेद्युः बता परेद्युः बता परेद्युर्द्रविणौ विनाययौ। यस उत्तम। भुवना सतीश भगिनी। भक्तेषु भक्तेन समानितस्त्वया पुरी वसन्नेकनिशां महासुखम् बता परेद्युर्द्रविणौ विनाययौ विचित्ररूपस्तव खल्वनुग्रहः भक्तेषु भक्तेन समानितस्त्वया पुरी वसन्नेकनिशां महासुखम् बता परेद्युर्द्रविणौ विनाययौ विचित्ररूपस्तव खल्वनुग्रहः। उत्तम। यदि याचिष्यमदास्य दच्युतः वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नधीः पुनः क्रमातपश्यन्मनिधि प्रमालयम् यदि याचिष्यमदास्य दच्युतः वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नधीः पुनः क्रमादपश्यन्मनिधि प्रमालयम्। So yadihi, if indeed ayachishyam, I had asked, if I had asked Achyutaha Krishna adasyat would have given,
but he didn't ask. Kuchala didn't ask. So if I had asked, Krishna would have definitely given. Bharyam kim vadami. That is, what shall I tell my wife? Iti, thus thinking, asau, he, tadukti leelasmita magnadhihi. Twadukti leelasmita magnadhihi. That is, twadukti, thy talk, leelasmita, playful smile, magnadhihi, with mind absorbed in that Lord's words as well as his beautiful smile. Punaha, then, kramat vrajan. Vrajan is here. Kramat, that is gradually walking on. Manidipram, that is Manidipram a house resplendent with gems. Manidipram apashyat, so apashyat was gradually walking with those thoughts. Then he saw this Manidipram a house resplendent with gems. He saw apashyat. So, saying to himself, if I had only asked, Krishna would certainly have given. What shall I tell my wife? And with his mind absorbed in thinking of thy talk and playful smile, he walked on and suddenly saw a house resplendent with gems. Yadikyayatishyamadasya dachutaha vadami bharyam kimiti vrajannasau twadukti leelasmidamagnadhih punaha kramatapasyan manidipram. Continue. Ona Satish Bhagini. Sorry, Sudha Suresh Bhagini. I think she recited. Yadihi Ayachishyam Yachishyam Ayachishyam Adasyat. See, Ajashyam Adasyat. So it will become ma, plus a, ma will come. Adasyat Achyutaha. Vadami bharyam. Kimiti. Prajannasau. Twadukti leela. Smita. Magnadhihi. Punaha. Ramat. Apasyan. Manidipram. Yadikyayachishyam Adasyat Achyutaha Vadami bharyam. Kimiti vrajannasau. Twadukti leelasmita magnadhihi. Punaha kramat. Apasyan. Manidipram. Yadikyayachishyam Adasya dachutaha
यदि ह्ययाचिष्यमदास्यदच्युतः यदि ह्ययाचिष्यमदास्यदच्युतः वदामि भार्यां किमिति व्रजन्नसौ वदामि भार्यां किमिति व्रजन्नसौ वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नधीः पुनः त्वदुक्तिलीलास्मितमग्नधीः पुनः त्वदुक्तिलीलास्मितमग्नधीः पुनः प्रमादपश्यन्मणिदीप्रमालयम् क्रमादपश्यन्मणिदीप्रमालयम् क्रमादपश्यन्मणिदीप्रमालयम् यदि ह्ययाचिष्यमदास्यदच्युतः वदामि भार्यां किमिति व्रजन्नसौ यदि ह्ययाचिष्यमदास्यदच्युतः वदामि भार्यां किमिति व्रजन्नसौ यदि ह्ययाचिष्यमदास्यदच्युतः वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नधीः पुनः क्रमादपश्यन्मणिदीप्रमालयम् त्वदुक्तिलीलास्मितमग्नधीः पुनः क्रमादपश्यन्मणिदीप्रमालयम् त्वदुक्तिलीलास्मितमग्नधीः पुनः क्रमादपश्यन्मणिदीप्रमालयम् यदि ह्ययाचिष्यमदास्यदच्युतः वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नधीः पुनः क्रमादपश्यन्मणिदीप्रमालयम् यदि ह्ययाचिष्यमदास्यदच्युतः वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नधीः पुनः क्रमादपश्यन्मणिदीप्रमालयम् जय श्री बालाजी भगिनी। यदि ह्ययाचिष्यमदास्यदच्युतः यदि ह्ययाचिष्यमदास्यदच्युतः वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नधीः पुनः क्रमादपश्यन्मणिदीप्रमालयम् यदि ह्ययाचिष्यमदास्यदच्युतः वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नधीः पुनः क्रमादपश्यन्मणिदीप्रमालयम् गिरिजा भगिनी। यदि ह्ययाचिष्यमदास्यदच्युतः वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नधीः पुनः प्रमादपश्यन्मणिदीप्रमालयम् यदि ह्ययाचिष्यमदास्यदच्युतः वदामि भार्यां किमिति व्रजन्नसौ तदुक्तिलीलास्मितमग्नधीः पुनः प्रमादपश्यन्मणिदीप्रमालयम् श्यामला भगिनी। यदि ह्ययाचिष्यमदास्यदच्युतः वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मिदमग्नधीः पुनः प्रमादपश्यन्मणिदीप्रमालयम् यदि ह्ययाचिष्यमदास्यदच्युतः वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मिदमग्नधीः पुनः प्रमादपश्यन्मणिदीप्रमालयम् उमा मुरली भगिनी।
यदि ह्ययाचिष्य मदास्यदच्युतः वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नधीः पुनः प्रमादपश्यन्मणिति प्रमालयम् यदि ह्ययाचिष्य मदास्यदच्युतः वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नधीः पुनः क्रमादपश्यन्मणिति प्रमालयम् किं मार्गविभ्रंश इति भ्रमन्क्षणं गृहं प्रविष्टः सददर्श वल्लभां सखीपरीतां मणिहेमभूषितां बुबोध च त्वत्करुणां महाद्भुताम् किं मार्गविभ्रंश इति भ्रमन्क्षणं गृहं प्रविष्टः सददर्श वल्लभां सखीपरीतां मणिहेमभूषितां बुबोध च त्वत्करुणां महाद्भुताम्. So, kim marga vibramshaha, that is, what, have I lost my way? So there was no this beautiful house, resplendent house before. Now there is houses come. So what, have I lost my way? Iti Brahman, iti Chanam Brahman. That is wandering thus for a moment. Griham Pravishtaha, entering the house. Saha, he, Dadarsha. Sakiparitam, sorry, not Saki, Sakiparitam. That is surrounded by female attendants. Manihema Bhushitam, adorned with gems and gold ornaments. Vallabham, his wife. Dadarsha, so. Twatkarunam, that is thy compassion. Mahadbhutam, as most wonderful. Bubodhacha, realized also. That is the Lord's compassion, because earlier we are told Khalvanugruha, Hitta Rupastava Khalvanugruha. So here you can see that Anugraham, Twatkarunam, Mahadbhutam. His wife was well dressed and ornamented with all attendants. Manihema Bhushitam Vallabham. Then Twatkarunam, Mahadbhutam, Twatkarunam, Bubodhacha. Understood the greatness of the Lord and also his compassionate nature. Wondering for a moment whether he had lost his way, he entered the house and saw his wife surrounded by female attendants and wearing ornaments of gold studded with gems. He then realized how wonderful thy compassion was. Kim marga vibramsha iti brahmanchanam griham pravishta sadadarsha vallabham sakhi paritam manihema bhushitam bubodha jatvat karunam mahadbhutam. Kalpagam Bhagini. Kim marga vibramsha. Kim marga vibramsha. Kim marga vibramsha. Iti brahmanchanam. Iti brahmanchanam. Iti brahmanchanam. Griham pravishtaha. Griham pravishtaha. Griham pravishtaha. Sadadarsha. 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 Vallabham. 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 Sakhi paritam. Sakhi paritam. Sakhi paritam. Manihema bhushitam. Manihema bhushitam. Manihema bhushitam. Bubodhacha. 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 Twatkarunam. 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 Mahadbhutam. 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 Kim marga vibramsha. Kim marga vibramsha. Kim marga vibramsha.
इति भ्रमन् क्षणम् इति भ्रमन् क्षणम् गृहं प्रविष्टः गृहं प्रविष्टः स ददर्श वल्लभाम् सददर्श वल्लभाम् सखीपरीताम् सखीपरीताम् मणिहेमभूषिताम् मणिहेमभूषिताम् बुबोध च त्वत्करुणाम् बुबोचत बुबोध च त्वत्करुणाम् बुबोध च बुबोध च त्वत्करुणाम् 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 महाद्भुताम् महाद्भुताम् किं मार्गविभ्रंश इति भ्रमन् क्षणम् किं मार्गविभ्रंश इति भ्रमन् क्षणम् गृहं प्रविष्टः स ददर्श वल्लभाम् गृहं प्रविष्टः स ददर्श वल्लभाम् सखीपरीताम् मणिहेमभूषिताम् सखीपरीताम् मणिहेमभूषिताम् बुबोध च त्वत्करुणाम् महाद्भुताम् बुबोध च त्वत्करुणाम् महाद्भुताम् किं मार्गविभ्रंश इति भ्रमन् क्षणम् गृहं प्रविष्टः स ददर्श वल्लभाम् किं मार्गविभ्रंश इति भ्रमन् क्षणम् यत् गृहं प्रविष्टः स ददर्श वल्लभाम् किं मार्गविभ्रंश इति भ्रमन् क्षणम् गृहं प्रविष्टः स ददर्श वल्लभाम् सखीपरीताम् मणिहेमभूषिताम् बुबोध च त्वत्करुणाम् महाद्भुताम् सखीपरीताम् मणिहेमभूषिताम् बुबोध च त्वत्करुणाम् महाद्भुताम् सखीपरीताम् मणिहेमभूषिताम् बुबोध च त्वत्करुणाम् महाद्भुताम् किं मार्गविभ्रंश इति भ्रमन् क्षणम् गृहं प्रविष्टः स ददर्श वल्लभाम् सखीपरीताम् मणिहेमभूषिताम् बुबोध च त्वत्करुणाम् महाद्भुताम् किं मार्गविभ्रंश इति भ्रमन् क्षणम् गृहं प्रविष्टः स ददर्श वल्लभाम् सखीपरीताम् मणिहेमभूषिताम् बुबोध च त्वत्करुणाम् महाद्भुताम् उत्तम अच्छा रूपकामत् भगिनी किं मार्गविभ्रंश इति भ्रमं क्षणं गृहं प्रविष्टः स ददर्श वल्लभाम् सखीपरीतां मणिहेमभूषितां बुबोध च त्वत्करुणां महाद्भुताम् किं मार्गविभ्रंश इति भ्रमन् क्षणं गृहं प्रविष्टः स ददर्श वल्लभाम् सखीपरीतां मणिहेमभूषितां बुबोध च त्वत्करुणां महाद्भुताम् उषा गोपाल भगिनी किं मार्गविभ्रंश इति भ्रमन् क्षणं गृहं प्रविष्टः स ददर्श वल्लभाम्
सखी परितां मणिहेम भूषितां बुबोध च त्वत्करुणां महाद्भुतां किं मार्गविभ्रंश इति भ्रमन् क्षणं गृहं प्रविष्टः सददर्श वल्लभां सखी परितां मणिहेम भूषितां बुबोध च त्वत्करुणां महाद्भुतां सखी परीताम सखी परितां सखी परितां सखी परीतां मणिहेम भूषितां भूषिताम् उत्तम रूपा मुखर्जी भगिनी किं मार्गविभ्रंश इति भ्रमन् क्षणं गृहं प्रविष्टः सददर्श वल्लभां सखी परीतां मणिहेमभूषितां बुबोध च त्वत्करुणां महाद्भुतां किं मार्गविभ्रंश इति भ्रमन् क्षणं गृहं प्रविष्टः सददर्श वल्लभां सखी परीतां मणिहेमभूषितां बुबोध च त्वत्करुणां महाद्भुताम्। ललिता सीतारामन भगिनी किं मार्गविभ्रंश इति भ्रमन् क्षणं गृहं प्रविष्टः सददर्श वल्लभां सखी परीतां मणिहेमभूषितां बुबोध च त्वत्करुणां महाद्भुतां किं मार्गविभ्रंश इति भ्रमन् क्षणं गृहं प्रविष्टः सददर्श वल्लभां सखी परीतां मणिहेमभूषितां बुबोध च त्वत्करुणां महाद्भुताम् सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरो मृतय्ययौ त्वमेव मापूरितभक्तवाञ्छितः मरुत्पुराधीश हरस्व मे गदान् सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरो मृतय्ययौ त्वमेव मापूरितभक्तवाञ्छितः मरुत्पुराधीश हरस्व मे गदान्. So Saha, he, that is the Kuchela, Ratnashalasu, in a gem-studded building, Ratnashalasu, Vasannapi, though residing in a gem-studded building, Swayam Samunnamat Bhakti Bharaha, Samunnamat Bhakti Bharaha, that is full of devotion which was growing of its own. Bhakti Bharaha, Swayam Samunnamat Bhakti Bharaha, that is full of devotion which was growing of its own. Amritayyayau, Amritayyayau, attained liberation. Attained liberation. Hey, Marutpurathisha, O Lord of Guruvayur, evam das, apurita bhaktavanchitaha, apurita bhaktavanchitaha. Apurita means fulfilled. Fulfilled. Bhaktavanchitam, the wish of devotees. Bhaktavanchitam, apuritam, fulfilled. You see, who does fulfill the wishes of devotees? Who does fulfill the wishes of devotees? Thou, that is Tvam, Megadan, my afflictions, Haraswa, eradicate my afflictions. Haraswa Megadan, Maritpura, hey Maritpura is a Haraswa Megadan. Though residing in a gem-studded house, Kuchela's devotion grew more and more and he attained liberation. Amritayayo. O Lord of Guruvayur, thou who does in this manner fulfill the wishes of devotees. Tameva Mapurita Bhaktavanchitaha. Fulfill the wishes of all devotees. Be considerate to eradicate my afflictions. Be considerate to eradicate my afflictions. Haraswa Megadan. Saratnashalasu vasannapi swayam samunnamat
मृतय्ययौ त्वमेव मा पूरितभक्तवाञ्छितः मरुत्पुराधीश हरस्व मे गदान् उमा के एन भगिनी सरत्नशालासु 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 वसन्नपि स्वयं वसन्नपि स्वयं वसन्नपि स्वयं समुन्नमत् समुन्नमद् समुन्नमद् भक्तिभरः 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 अमृतय्ययौ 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 त्वमेवं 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 आपूरित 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 भक्तवाञ्छितः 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 मरुत्पुराधीश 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 हरस्व मे गदान् हरस्व मे गदान् हरस्व मे गदान् सरत्नशालासु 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 वसन्नपि स्वयं वसन्नपि स्वयं वसन्नपि स्वयं समुन्नमत् समुन्नमद् समुन्नमद् भक्तिभरः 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 अमृतय्ययौ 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 त्वमेव मा पूरित त्वमेव मा पूरित त्वमेव मा पूरित भक्तवाञ्छितः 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 मरुत्पुराधीश हरस्व मे गदान् मरुत्पुराधीश हरस्व मे गदान् मरुत्पुराधीश हरस्व मे गदान् रत्नशालासु वसन्नपि स्वयं सरत्नशालासु वसन्नपि स्वयं सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरोऽमृतय्ययौ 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 त्वमेव मा पूरितभक्तवाञ्छितः त्वमेव मा पूरितभक्तवाञ्छितः त्वमेव मा पूरितभक्तवाञ्छितः मरुत्पुराधीश हरस्व मे गदान् मरुत्पुराधीश हरस्व मे गदान् मरुत्पुराधीश हरस्व मे गदान् रत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरोऽमृतय्ययौ सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरोऽमृतय्ययौ सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरोऽमृतय्ययौ त्वमेव मा पूरितभक्तवाञ्छितः मरुत्पुराधीश हरस्व मे गदान् त्वमेव मा पूरितभक्तवाञ्छितः मरुत्पुराधीश हरस्व मे गदान् त्वमेव मा पूरितभक्तवाञ्छितः मरुत्पुराधीश हरस्व मे गदान् सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरोऽमृतय्ययौ त्वमेव मा पूरितभक्तवाञ्छितः मरुत्पुराधीश हरस्व मे गदान् सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरोऽमृतय्ययौ त्वमेव मा पूरितभक्तवाञ्छितः मरुत्पुराधीश हरस्व मे गदान् इति श्रीमन्नारायणीये इति श्रीमन्नारायणीये इति श्रीमन्नारायणीये चेलोपाख्यानं नाम चेलोपाख्यानं नाम
कुचेलोपाख्यानं नाम सप्ताशीतितमं दशकं समाप्तम् सप्ताशीतितमं दशकं समाप्तं सप्ताशीतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते Once together, ma'am. Once together. इति श्रीमन्नारायणीये कुचेलोपाख्यानं नाम सप्ताशीतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते Oh, that's it. सुजाता लट्कर् भगिनी सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरो मृतय्ययौ त्वमेव मा पूरितभक्तवाञ्छितः मरुत्पुराधीश हरस्व मे गदान् सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरो मृतय्ययौ त्वमेव मा पूरितभक्तवाञ्छितः मरुत्पुराधीश हरस्व मे गदान् इति श्रीमन्नारायणीये कुचेलोपाख्यानं नाम सप्तशीतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते उत्तम सप्ताशीतितमं दीर्घ is there सप्ताशीतितमं दशकं समाप्तम् सप्ताशीतितमं दशकं समाप्तम् उत्तम उत्तम विजया चक्रपाणि भगिनी सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरो मृतय्ययौ त्वमेव मा पूरितभक्तवाञ्छितः मरुत्पुराधीश हरस्व मे गदान् सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरो मृतय्ययौ त्वमेव मा पूरितभक्तवाञ्छितः मरुत्पुराधीश हरस्व मे गदान् इति श्रीमन्नारायणीये कुचेलोपाख्यानं नाम सप्ताशीतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते विजयलक्ष्मी मूर्ति भगिनी सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरो मृतय्ययौ त्वमेव मा पूरितभक्तवाञ्छितः मरुत्पुराधीश हरस्व मे गदान् सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरो मृतय्ययौ त्वमेव मा पूरितभक्तवाञ्छितः मरुत्पुराधीश हरस्व मे गदान् इति श्रीमन्नारायणीये कुचेलोपाख्यानं नाम सप्ताशीतितमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते राधिका भगिनी सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरो मृतय्ययौ त्वमेव मा पूरितभक्तवाञ्छितः मरुत्पुराधीश हरस्व मे गदान्
सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरो मृतय्ययौ त्वमेव मा पूरितभक्तवाञ्छितः मरुत्पुराधीश हरस्व मे गदान् इति श्रीमन्नारायणीये कुचेलोपाख्यानन्नाम सप्ताशीतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते Over. Yes, Mahoday. Okay. I'll turn the full slokas. अथ श्रीमन्नारायणीयं सप्ताशीतितमं दशकं कुचेलोपाख्यानम् कुचेलनामा भवतः सतीर्थ्यतां गतः स सान्दीपनिमन्दिरे द्विजः त्वदेकरागेण धनादिनिस्पृहः दिनानि निन्ये प्रशमी गृहाश्रमी समानशीलापि तदीयवल्लभा तथैव नो चित्तजयं समेयुषी कदाचिदूचे पतवृत्तिलब्धये रमापतिः खिन्न सखा निषेव्यते इतीरितोऽयं प्रियया क्षुधार्तया जुगुप्समानोऽपि धने मदावहे तदा त्वदालोकनकौतुकात्ययौ वहन् पटान्ते पृथुकानुपायनम् गतोऽयमाश्चर्यमयीं भवत्पुरीं गृहेषु शैव्या भवनं समेयिवान् प्रविश्य वैकुण्ठमिवापनिर्वृतिं तवादिसम्भावनया तु किं पुनः प्रभूजितं प्रियया च वीजितं करे गृहीत्वा कथयः पुरा कृतं यदिन्धनार्थं गुरुदारचोदितैः अपर्तुवर्षन् तदमर्षिकानने त्रपाजुषोऽस्मात् पृथुकं बलादथ प्रगृह्य मुष्टौ सकृदाशिते त्वया कृतं कृतन्नन्वियतेति सम्भ्रमात् रमा किलोपेत्य करं रुरोधते भक्तेषु भक्तेन समानितस्त्वया पुरीं वसन्नेकनिशां महासुखं बता परेद्युर्द्रविणं विना ययौ विचित्ररूपस्तव खल्वनुग्रहः यदि ह्ययाचिष्यमदास्यमच्युतः यदि ह्ययाचिष्यमदास्यदच्युतः वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मिदमग्नधीः पुनः क्रमादपश्यन्मणिदीप्रमालयम् किं मार्गविभ्रं च इति भ्रमन् क्षणं गृहं प्रविष्टः स ददर्श वल्लभां सखीपरीतां मणिहेमभूषितां बुबोधज त्वत्करुणां महाद्भुताम् सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरो मृतय्ययौ त्वमेव मा पूरितभक्तवाञ्छितः मरुत्पुराधीश हरस्व मे गदान् इति श्रीमन्नारायणीये कुचेलोपाख्यानं नाम सप्ताशीतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते. I can do some revisions. Yes. ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परब्रह्मणे नमः अथ श्रीमन्नारायणीयं सप्ताशीतितमं दशकं
कुचेलोपाख्यानं कुचेलनामा भवतः सदीध्यतां कुचेलनामा भवतः सदीध्यतां गतः स शान्तिपणिमन्दिरे द्विजः त्वदेकरागेण धनादिनिःस्पृहः दिनानि निन्ये प्रशमी गृहाश्रमी Bhavatas satirtyatam. When you said Kuchelanama Bhavatas satirtyatam, Bhavata. कुचेलनामा भवतः सतीत्यतां गतः स शान्तिपणिमन्दिरे द्विजः त्वदेकरागेण धनादिनिःस्पृहः दिनानि निन्ये प्रशमी गृहाश्रमी When you chant this Gatassa, Bhavatassa, Bhavatas satirtyatam, one is also you should add here. Uttam. कुचेलना Done. Read correctly. समानशीलापि तदीयवल्लभा तथैव नोचित्तजयं समेयुषी कदाचिदूचे बत वृत्तिलब्धये रमापतिः किन्न सखा निषेव्यते इतीरितोऽयं प्रियया सुधातया जुगुप्समालोऽपि धरे मदावहि तदा कौतुकार्ययौ वहन् पठन्ते Uttam. गतोऽयमाश्चर्यमयीं भवत्पुरीं गृहेषु शैब्या भवनं समे इवान् प्रविश्य वैकुण्ठमिवापनिर्वृतिं तवातिसम्भावनया तु किं पुनः प्रपूजितन्तं प्रियया च प्रपूजितं प्रियया च वीजितं करे गृहीत्वा कथयः पुरा कृतं यदिन्धनार्थं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने त्रपाजुषोऽस्मात् पृथुकं बलादथ प्रगृह्य मुष्टौ सकृताशिते त्वया कृतं कृतन्नन्वियतेति सम्भ्रमात् रमा किलोपेत्य करं रुरोधते भक्तेषु भक्तेन समानितस्त्वया पुरी वसन्नेकनिशां महासुखम् बतापरेद्युर्द्रविणौ विना ययौ विचित्ररूपस्तव खल्वनुग्रहः यदि ह्ययाचिष्यमदस्य दुच्युतः वदामि भार्यं किमतिव्रजन्नसौ त्वदुक्तिलीलास्मितमग्नधिः पुनः क्रमादपश्यन्मणिदीप्रमालयम् Ashtupada once again. यदि ह्ययाचिष्यमदस्य दच्युतः वदामि भार्यं किमति Bharyam Dirkha is there. sorry वदामि भार्यां किमति व्रजन्नसौ किमिति व्रजन्नसौ किमिति व्रजन्नसौ किं मार्गवि
किं मार्गविभ्रंश इति भ्रमन् क्षणं गृहं प्रविष्टः स ददर्श वल्लभां सखीपरीतां मणिहेमभूषितां बुबोध च त्वत्करुणां महाद्भुताम् सरत्नशाला सुवसन्नपि स्वयं समुन्नमद्भक्तिभरो मृतय्ययौ त्वमेव मापूरितभक्तवाञ्छितः मरुत्पुराधीश हरस्व मे गदान् इति श्रीमन्नारायणीये कुचेलोपाख्यानं नाम सप्ताशीतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते उत्तम धन्यवाद conclude here सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः धन्यवादाः पुनर्मिलामः राम राम राम